रुघाम्बरुः नमस्ते सोममवधुमदाय रसो अच्युतः पूर्वस्वः गणेशाम्बिकाभ्यां नमः गन्धोद्वर्धनस्नानं समर्पयामि बेंबे वखत जल चढ़ावो गन्धोद्वर्धनस्नानंदे शुद्धोदकस्नानं समर्पयामि शुद्धयाचमनीय जलंच समर्पयामि चंदन चोखावाळो पुष्प पधरावो पूर्व पूजार्थे सकलोपचारार्थे अर्धोर्धो કરી નાખો બંને માણસો પધરાવો અથવા બીજું પુષ્પ લઈ લો ચાલો पूर्वस्वः पूर्वपूजार्थे सकलोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि चमची जल भरी राखो अनेन पञ्चामृतादि पूर्वांग प्राक् पूजनेन गणेशाम्बिकौ त्रासमा बजावो नमः चढ़ावेलो पुष्प लई सूंघी आंखे मस्तके स्पर्श करावो लई लो पुष्प चढ़ावेलो सूंघो आंखे मस्तके स्पर्श करावो हाथ धोवाना पात्रमा मूको नीचे हाथ धोवानी थाળી છે ને ત્યાં મૂકો એમાં હાથ ધોઈ નાખો आग्राय निर्माल्यम उत्तरे विसृज्य बहिर्पात्रे हस्तं प्रक्षाल्य पाछू एक चंदन चोखा वाळो पुष्प लई भगवान ने चढ़ावो पुनः अभिषेकार्थे सर्वोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि शृंग्यां जलं प्रपूर्य अभिषिञ्चेत ओम नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुः कामार्थसिद्धये वक्रतुण्डं च द्वितीयम् एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विगतमेव च सप्तमं विघ्नराजं च धूम्रवर्णप्रकाशमं नवमं बालचन्द्रं च दशमं तो विनायकं द्वादशं गणपतिर्द्वादशं तु गजाननं द्वादशेर्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः च विघ्नभयं तस्य सर्वशक्तिकरं विद्यार्थी लभते विद्याधरार्थी लभते धनं बुद्धार्थी लभते पुत्रान् मोक्षार्थी लभते जपेत गणपति स्तोत्रं सद्गिरवासे फलं लभेत् संवत्सरेण सिद्धिं च लभते पश्चाद्यो ब्राह्मणेभ्यश्च लिखितवाक्यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः सर्वमाताजी पर अभिषेक करो हिरण्यवर्णां हरिणीं सुवर्णां रजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः महावः जातवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यमन्देयं रामसुभं पुरुषाणः सर्वपूर्वां रथमत्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहवये श्रीमार्देवेन जोषतां सोऽस्मितां हिरण्यप्राकारां मधुरां ज्वलन्तीं तृप्तां सर्वयन्तीं पद्मेष्टितां पद्मवर्णां तां नोपवे चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टां उदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य तां त्वां वृणे आदित्यवर्णेतप्रचोदितादो वनस्पतिस्तववृक्षोढबिल्वः तस्य फलानि तत्रानुदन्तु मायन्तरायश्च बाह्याल उपैतुमां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽसु राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे श्रामलां ज्येष्ठां लक्ष्मीं नास्याम्यहमभूतिं समृद्धिं च सर्वाणि ऋणोदमेन्द्रभारतपारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपहवये श्रिया कामाकूतिं वाचा सत्यमति मयि पशूनां रूपमन्यस्य मयि श्रीशैलान्यसहर्दनेन प्रजाभूता मयि सम्भवतरतमश्रियं वासे नैकूले मातरं पद्ममालिने वज्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां जलमीं लक्ष्मीं जातवेदो महाराम्यः कर्णीं यस्तिं सुवर्णां हेममालिनीं सूर्याभिर्णमयीं लक्ष्मीं जातवेदो महावः जातवेदो लक्ष्मीमनपगामिनीं यस्याभिर्नियं प्रभूतं गावोदस्य सुखं विन्देयं पुरुषाणां यः सचेतनो भूत्वा जुहुयादाद्यमन्वहं सुखं पञ्चदशरथं च श्रीकामः सततं जपेत् ॐ अमृताभिषेको अस्तु अस्तु अमृताभिषेकः अभिषेकं समर्पयामि शुद्धोदक स्नान प्रयोगः બેન તમારે કળશ રાખવાનો છે પાણીનો જલ પધરાવવાનું છે ભાઈ તમારે મૂર્તિને હાથમાં લઈ સ્નાન કરાવવાનું છે ભગવાનની મૂર્તિને સ્નાન કરાવવા માટે તમારે બેક સાઈડ ફેરવવી હોય તો ફેરવી શકાશે આખી મૂર્તિ ઉલટી નહીં કરવાની સ્નાન થઈ ગયા પછી ખંચેરવાની નહીં મહારાજને આપી દેવાની એટલે લૂછીને પાછા હતા ત્યાં જ પધરાવી આપશે ગણપતિ દાદાની મૂર્તિ લ્યો સ્નાન કરાવડાવો હરિ ઓમ शुद्धवालः सर्वशुद्धवालो मणिवालस्तयास्विनाः श्वेतः श्वेताक्षौरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलिप्ता रौद्रानभोरूपाः
सिन्धु शुष्कलद्धरङ्ग भङ्गरञ्जितम् द्विषस्तु पाप जात जात कारिवारि संयुतं कृतान्तदूत कालभूत भीतिहारि वर्मदेः त्वदीय पाद पंकजं नमामि देवी नर्मदे नर्मदे हर पूर्वस्वः गणेशाम्बिकाभ्यां नमः शुद्धोदक स्नानं समर्पयामि। एक खाली डोल હોય તો એક ખાલી ડોલ અહીંયા મોકલાવજો તો આપણે પૂજાનું પાણી કાઢવા થાય, અથવા તો ડાયરેક્ટ કોઈ ખાલી કરી દો ઝાડના થડમાં તોય વાંધો નહીં। મોટા ઝાડમાં પધરાવજો। નાળાછડીનો ગોળ વાળેલો ટુકડો ભગવાનને હારની માફક અર્પણ કરી દો, હારની જેમ પહેરાવી દો। ઓમ સુજાતો જ્યોતિઘાન સહ સર્મવરૂતમા સદસ્વઃ વાસો અગ્ને વિશ્વરૂપગ્ગો સંયયસ્પ વિભાવસો। ગણેશાંબિકાભ્યાં નમઃ વસ્ત્રાર્ધે રક્તસૂત્રમ સમર્પયામિ। ભગવાનની બંને ભગવાન પાસે ચરણમાં જનોઈ પધરાવી દો। ओम यत्नोपवीतं परमं पवित्रं प्रजापतिर्यत् सहजं पुरस्तात् गणेशाम्बिकाभ्यां नमः उपवीतं समर्पयामि। 3 चमची वाटकीમાં જળ છોડો। वस्त्र उपवीतान्ते शुद्धोदक स्नानान्ते च इमानि आचमनीयानि समर्पयामि। भाई चंदनની વાટકી રાખે, બેન કંકુની વાટકી રાખે। બંને ભગવાનને પ્રથમ ચંદનથી પછી કુમકુમથી ભગવાનને તિલક લગાવી જાઓ। ओम त्वां गन्धर्वा अखनं स्वामिन्द्र स्वां बृहस्पतिः त्वामोघदे सोमो राजा। गणेशाम्बिकाभ्यां नमः गन्धं समर्पयामि। अक्षत चढ़ावो भगवान ने। ओम अक्षन्नमे मदन्धजवप्रिया अधोघत अस्तोघत स्वभानवो विभ्रान्नविष्टयामति जोजान विन्द्रते हरि अक्षदान समर्पयामि। भगवानना पात्रमा चारे बाजुए पुष्पो पधरावो। ओम ओघधीः प्रतिमोदद्वं मुक्पवतीः प्रसोवतीः अस्वा इव सजिद्वरिर्पेरुदः पारैष्णवः भूर्भुवस्वः गणेशाम्बिकाभ्यां नमः प्राप्त पुष्पाणिं समर्पयामि। गणपति दादा कने धरो चढ़ावो। बन्ने भगवान कने बिल्व पत्र पण अर्पण करो। ओम कांडात् कांडात्तरो हन्ति बरुघः बरुघस्परि एवानो दुर्बे प्रतनु सहस्रेण सतेन च गणेशाय दुर्वानङ्कुरान् समर्पयामि। ओम नमो बिल्बिने च कवचिने च नमो कर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च। गणेशाम्बिकाभ्यां नमः बिल्वपत्राणिं समर्पयामि। सकल सौभाग्य परिमल द्रव्यम अबील गुलाल हरदर सिंदूर वच्चोवच पुष्प बोड़ी एक साथे चारे वस्तु अर्पण થઈ જશે। વચ્ચોવચ બોડી અને ખંચેરો ભગવાન ઉપર। હા, હાથ લગાવો બેન। ओम अहिरीव भोगैः वर्जयति बाहुं ज्याया हेतिं परिबाधमानः हस्तगनो विषवा वयुनानि विद्वान् पुमान् पुमाग्नौ संपरिपातु विश्वतः। गणेशाम्बिकाभ्यां नमः सकल सौभाग्य परिमल द्रव्याणि समर्पयामि। धूपम धूपनी कांडी महाराज प्रगटावीने आपे छे। अगरबत्ती जमणा हाथथी पकड़ी गोળ गोળ भगवान बन्ने भगवानना स्वरूप सामे घुमाववानी, પછી ડાબા હાથની અંદર પકડવાની, જમણા હાથથી ભગવાનને ધૂપ અર્પણ કરવાનું। ચાલો બંને માણસો એક એક અગરબત્તી લઈ લો। ओम ब्राह्मणोस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तदस्य वैश्यः पदव्याग्शूद्रो अजायत। गणेशाम्बिकाभ्यां नमः। धूपम आघ्रापयामि। अगरबत्ती महाराज ने आपी दो। दीवो तपेलीमां मूकी दो। बीजी तपेली हती ने आपणे घरे 2 तपेली मूकी दो। भगवान ने दीप बतावो। हाँ बताओ। हरि ओम चंद्रमा मनसो जात
तच्चक्षुः सूर्यो अजायत श्रोत्राद् वायुश्च प्राणश्च मुखादग्निर्जायत गणेशाम्बिकाभ्यां नमः दीपकं सन्दर्शयामि नैवेद्यं निवेदयामि पुरतः पीठे नैवेद्यं निधाय आसीदन्तरिक्षघोषीर्ष्णोर्द्योः समवर्तत तद्भ्यां भूमिर्दिशः शरोत्तरात् तथा लोका अकल्पयन् ॐ सिद्धिबुद्धिसहित गणेशाय नमो मयि क्लीं क्लीं चामुण्डायै विच्चै मूलमन्त्रेण नैवेद्यं सम्प्रोक्ष्य भैरवान् नैवेद्यम् અમૃતિકૃત્ય ડાબા હાથનો પડદો રાખવાનો છે પહેલા જોઈ લેજો જમણા હાથની 5 આંગળી ભેગી કરી આવી રીતના 5 વખત ભગવાનને ગ્રાસ કેતા કોડિયાની મુદ્રાથી 5 વખત જમાડવાના છે અર્પણ કરો નૈવેદ્ય ચાલો ઓમ પ્રાણાય સ્વાહા ઓમ અપાનાય સ્વાહા ઓમ વ્યાનાય સ્વાહા ઓમ ઉદાનાય સ્વાહા ઓમ સમાનાય સ્વાહા પવાલો ઉપર મૂકી દો ચમચી ભરીને જલ પધરાવો પવાલો તમારું બેન ઉપર લઈ લો एक चमची वाटकी में जल खाली करो परब्रह्मणे परमात्मने नमः मध्ये सलिलं समर्पयामि नमस्कार करो पूज्यमान देवतान् प्रार्थयामि फरीथी भगवान ने बीजी वखत जमाड़ी दो ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा 4 चमची जलनी खाली करो उत्तराभूषणं चैव हस्तप्रक्षालनं तथा मुख प्रक्षालनार्थाय दत्तं ते जलबिन्दुना उत्तराभूषणादिकं समर्पयामि जलनी चमची पकड़ी राखो हरिः ओम जत्पुरुगेण हविघादेवा जत्नमदन् भतब्बसन्दोस्या ભગવાનની પાસે નૈવેદ્ય છે એની પાસે એની બાજુમાં છે મુખવાસ છે ઇલાયચી લવિંગ તજ પાનનું સોપારી બિરલાનું પાન અને ટોપરું એ ભગવાનને મુખવાસમાં અર્પણ કરીએ ગણેશાંબિકાભ્યાં નમઃ મુખવાસાર્થે ઉગી ફલતાંબૂલમ સમર્પયામિ ફરીથી જલ પકડી રાખો હવે ફળ અર્પણ કરીશું ભગવાનની પાસે ફળો પણ મૂકેલા છે ओम जाहा फलिनीर्जा अफला अपुष्पायाश्च पुष्पिणीः बृहस्पते प्रसुष्टस्तानो मुञ्चन्त पक्वोऽथ गणेशाम्बिकाभ्यां नमः ऋतुफलानि पीठे समर्पयामि दक्षिणां कई छोटा पैसा लईने बैठा छो कई छोटा छे पैसा दानंजदपूर्तंजाश्च दक्षिणाः तदग्निर्वैश्वकर्मणः स्वदेवी गुणो पूर्वस्वः गणेशाम्बिकाभ्यां नमः राष्ट्रकृत द्रव्य दक्षिणां समर्पयामि नीराजनम् ઊભા થઈ જાઓ ભગવાનની આરતી કરી દઈએ ઊભા થઈને એટલે તમારે પગે ફ્રી થઈ જાય બે કામ બેસવાનો અભ્યાસ બહુ હોય નહીં સતત પલાખી વાળીને બેસવું પડે એટલે થોડું હા એ તો હાવ સરળ તો નથી નમઃ ઇતિ સંપૂજ્ય ગણપતિ ભગવાન की जय कुलदेवी मात की जय जय गणपति देवा प्रभु जय गणपति देवा प्रेम थके प्रभु तारी भाव थके प्रभु तारी करिए नित्य सेवा ओम जय गणपति देवा विघ्नेश्वर वरदायक शंभो सुखदाता स्वाद शंभो सुखदाता प्रथम तुम्हारो प्रथम मारो दर्शन हरिये विभुदाय
ઓમ જય ગણપતિ દેવા ચતુર્થી માસ છે ભાદરવો પ્રભુ માસ છે ભાદરવો સકલ ભક્તોને સ્નેહ સકલ ભક્તોને સ્નેહ ઉત્સવ યાદ રવો ઓમ જય ગણપતિ દેવા સાવકી બાલાકારી આરતી ઉતારી માયારતી ઉતારું દેવું કર જોડીને વિનવો કરો સુનો સારું ઓમ જય ગણપતિ દેવા વિઘ્નેશ્વરને આરતી દે કોઈ ગાશે પ્રભુ દેવ ભાવે ગાશે ઉમાવતને પ્રતાપે ઉમાવતન મિત્ર પાપે સંકટ સહુ જાશે ઓમ જય ગણપતિ દેવા कर्पूर गौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि मङ्गलं भगवान् विष्णुर्मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षौ मङ्गलायतनौ हरिः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते बेसी जाओ गणपति भगवान की जय कुलदेवी मात की जय जलेन नीराजनम प्रदक्षिणावर्तनम भगवान आरती आपो देववंदनम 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 बे हाथ आरती ઉપર તપાવી જાતે આરતી લઈ લ્યો आत्मरक्ष कल्याणार्थे स्वात्माभिवन्दनम् स्थापितं पुरतस्तव हे रमे सकलावाप्तिर्भवेत् जन्मनि जन्मनि विशेषार्घ्यफलं पीठे समर्पयामि प्रार्थयेत् विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्विताय नागाननाय श्रुतियज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते बालरविद्युते निन्दुकिरीटा तुङ्गकुचाम्रय नत्रययुक्तं स्मिरमुखीम्बर दांकुशपासा भीतिकरां प्रभ जय भुवनेशिं भूर्भुवस्वगणेशाम्बिकाभ्यां नमः क्षमां प्रार्थयामि नमस्कारान् नमस्करोमि जल्नि चमची करो यथाशक्ति कृतेन लाभोपचार पूजनेन गणेशाम्बिकौ प्रियेतान्नमः जल छोड़ी दो गणपति भगवान की जय कुलदेवी मात की जय બંને માણસો મુદ્રા બનાવી કળશને હાથ સ્પર્શ કરાવી દો બે હાથ કાઢો દો દૂર પડતો હોય તો તમે કા નજીક આવી જાવ નકર કળશ નજીક લઈ લો તમને ફાવે એવું ગોઠવી લેવાનું હેરાન થવાનું નહીં કારણ કે અડધો કલાક હેરાન થવાનું થઈ ગયું પણ અમારો અડધા કલાક વારો આવે છે એટલે તમારે ખોટું નથી થવું નહીં એમ બરાબર ફાવે એવું ગોઠવી લેવાનું ओम महिद्योः पृथिवी जलैवं दद्नं विमिक्षतं विपरीतकान्नौ भरीमभिः मोक्षजल समोदं दशोमेन सहरत्नजस्मिन् ओम आजगर गणसंमज्जाद्भाविषन्ध्यन्तभः वनौर्जानि वरदस्वसानः सहस्रं दुक्षौरुधारा वैशपदे पुनर्मा विशदाद्रैः ओम ब्रह्मचक्रं मनोजगुणश्रेष्ठं ओम त्वां गन्धर्वा अहनस्माविन्द्रस्वां बृहस्पतिर्वामो गदे सोमो राजा बुधवान् यक्षमादमुच्यत
दीर्घामन प्रसिद्धमायुर धन्देवो वासुदेवन्यपाणि प्रतिगमन प्रतिजनपाणि नटकुबेरपाणिनां वयो ओम जावो कदेहे गुरुवाजादा देवीभ्यसिरुगम्बुरामनैन पुत्रिणामः घोषतं धामानि सप्तचा ओम गांडात्यानदुर्मन्दुरुका पुरुषपरि देवानो दुर्वे प्रतनुसहस्रेण सतेन च ओमस्मद्धेवो निरदनं ब्रह्मेवो वसदिक्यदागो भाजयित्किला सदजसनवधपूरुखम्मा ओम शियोना प्रतिदिनो भवान् कृष्णानि देशानि दत्तानः सर्वसप्रथाः ओम जाहा वरुणिर्जा अबला अपुष्पाजा समुद्रणिः महेश्वरिः प्रसूदास्तानो गुंसन्वग्गो हसः ओम परिवारपतिः कविहत्यान्यक्रमे तददत्तानि दासु ओम हिरण्यगर्भः समप्रतताग्रे भूतस्य जातः पतिरेकयासीता सदाधारपृथिविद्यां देवाङ्गस्मै देवाय अभिखाप्य देवा ओम युवासुवासः प्रवीदागासौ श्रियान् भवतिजायमानः कन्धीरासः पवन्ति स्वध्योरसादेवयन्तः ओम पूर्णादरवीपरावत सुपूर्णा पुनरापत वस्नैव विकरीणावहादिकमुर्जभौ सतक्रतो जमनात्मा चोखा ले लो ओम तदवाजामि ब्रह्मणा बन्दमानस्तदा शास्त्रे जजमानो हविर्भिः अहेतमानो ब्रह्मणे बुद्धिसुगोधमानायुः प्रमोदी कलशोपरभद्रावो अस्मिन् कलशे वर्णं साङ्गं सपरिवारं सायुधं सशक्तिकम् आवाहयामि ओ वरुणः सुप्रतिष्ठितो वरदो भव वं वरुणाय नमः सकलोपचारार्थे विराट्लगविदो गन्धाक्षरपुष्पाणिं समर्पयामि शंसिपरिजल्पवनिमधि पाठ्यमभद्रावोनेन पूजनेन वरुणसाङ्गशपरिवार प्रीयतान् आचार्यलगविदो ब्रह्माण्डोदरतीर्थानि करे स्पृष्टानि ते रवे तेन सत्येन मे देवा तीर्थं देहि दिवाकर व्यास जोड़ी वंदन करी दो पाशपाणि नमस्तुभ्यं पद्मिनी जीवनायकः पुण्याः वाचनं यावत्तावद्वं सन्निधो भव હવે તમારે બંને ગોઠણવાળી અને વજ્રાસનમાં બેસવાનું છે આવશે ને બતાવી મારે જો આવી રીતે બેસવું अवनिं गुरुदजानुमण्डलः कमलमकुलसदृशी मञ्जलिं शिरस्याधार्य दक्षिणेन पाणिना स्वर्णपूरितं कुलसं धारयित्वा वदेत फ्लेट कर दियो पासे टिपक सीधा कर दो हां रेडी आम हाथ રાખો જો આમ રાખો આમ ઊંચા કરો હાથ હા હજી થોડા ઊંચા કરો બસ નજીક રાખો કપાળની હાથ લગાવો બેન હાથ લગાવો ચાલો ओम त्रीणि पदावि चक्रमे विष्णुर्गोपादाभ्यः तो धर्माणि धारयन् ओम दीर्घानागानद्योगिरे श्रीविष्णुपदानि च तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्मिति भवन्तो ब्रुवन्तो तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तो ओम त्रीणि त आहुतिविबन्धनानि धृण्यप्सो धृण्यन्तः समुद्रे उतेवमे वरुणस्सन् सर्वं यदराद आहुः परमं जनित्रम् ओम दीर्घानागानद्योगिरे विष्णुपदानि च तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्मिति भवन्तो ब्रुवन्तो तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तो ओम त्रया देवा एकादश त्रयस्त्रिगुंशाः सुरादशः बृहस्पति पुरोहिता देवस्य सविदुः सवे देवा देवैरवन्तु माम् ओम दीर्घानागानद्योगिरे हस्तिने विष्णुपदानि च तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्मिति भवन्तो ब्रुवन्तो तेनायुः प्रमाणेन पुण्यं पुण्याहं दीर्घमायुरस्तु कपाळी अडाडो कळस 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 मातृदेवो भव बाजूમાં ઢળાવો લઈ લો બેન કળશ લઈ લો હા સરખા બેસી જાઓ તમે સરખા બેસી જાઓ પિતૃદેવો ભવ आचार्य देवो भव कलश हाँ अभी तुम्हारे अतिथि देवो भव परस्पर देवो भव अवधूत चिंतन श्री गुरुदेव दत्तः ईशान्यां निधाय ब्राह्मणानामस्ते सुप्रोक्षितादिकरणम् जे वस्तु तमने बताववामां आवी એ તમારી બાજુમાં શાસ્ત્રીજી છે એમના જમણા હાથની અંદર મૂકવું આવવાનું છે ચમચી ભરી અને જલ પધરાવવું ઓમ શિવા આપઃ સભ્ય તમે હાથ લગાવી દો ખાલી ઓમ શિવા આપઃ સંતો શિવાપઃ સૌમનસ્યમસ્તુ પુષ્પની પાંખડી હસ્તો સૌમનસ્યમ વેદાના ચોખાના અક્ષદંચ અરિષ્ટંચ સ્તુ વસ્ત્વક્ષદમરિષ્ટંચ
चंदन चोखावड पुष्प गंधा बांधो सौमंगलिता स्मृति भवन्तो ब्रुवन्तो गंधा बांधो सौमंगलिता स्तोक्षता बांधो आयुष्यमस्मृति भवन्तो ब्रुवन्तो अक्षता बांधो आयुष्यमस्तु पुष्पं बांधो संश्रियमस्मृति भवन्तो ब्रुवन्तो पुष्पं बांधो संश्रियमस्तु तांबूल बांधो ऐश्वर्यमस्मृति भवन्तो ब्रुवन्तो तांबूल बांधो ऐश्वर्यमस्तु भोगी फल बांधो बहुफलमस्मृति भवन्तो ब्रुवन्तो भोगी फल बांधो बहुफलमस्तु दक्षिणा बांधो बहुदेयं च स्मृति काही दक्षिणा पण पधरावજો અંદર